योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः शास्त्रानुरागिणः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन पूज्यानां श्रीमच्छङ्कराचार्याणाम् अनुग्रहेण अद्य पुनरेकवारं फाल्गुनमासे शुक्लपक्षे द्वादश्यां भौमवासरे एतदनुसारं मार्चमासस्य 11 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मिलित्वा विद्यायात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः कथयन्ति यत् जीवब्रह्मणोः ऐक्यमस्ति। एवं च आत्मकल्याणाय यदि कुत्रचित् जहल्लक्षणया ज्ञानं प्राप्तव्यमस्ति चेत् जहल्लक्षणया, अजहल्लक्षणया ज्ञानं प्राप्तव्यमस्ति चेत् अजहल्लक्षणया, किन्तु यथा कथमपि अनुभूतिः कर्तव्या। मुख्यं कार्यमिदमस्ति अस्माकं जीवनस्य। आत्मज्ञानाय वेदान्तविद्यायै भगवत्पादाः विवेकचूडामणौ कथयन्ति। विवेकचूडामणिरिति दार्शनिकग्रन्थः अस्ति, अतः अत्र किमपि विशिष्टं दर्शनं भवेत् तर्हि जिज्ञासा कर्तव्या। यदिदं विशिष्टं दर्शनं केन प्रकारेण भविष्यति, किं कृत्वा भविष्यति, यदि तत् कर्तव्यं भवति चेत् कर्तव्यम्। अतः जीवब्रह्मणोः ऐक्यं प्रतिपादयन्ति भगवत्पादाः। इदानीम् एकः नूतनः विषयः अस्ति ब्रह्मभावना। विषयः अस्ति ब्रह्मभावना। एतस्मिन् सन्दर्भे अस्माभिः चर्चा कर्तव्या वर्तते। विवेकचूडामणौ विविधाः लघु लघु विषयाः निरूपिताः सन्ति। तर्हि एतस्य बिन्दोः नाम अस्ति ब्रह्मभावना। तत्त्वमसीति महावाक्यं विवेचितं लक्षणया च ज्ञापितम्। इदानीं ब्रह्मभावना विषये जिज्ञासा कर्तव्या, शुश्रूषा कर्तव्या, सावधानेन श्रोतव्यम्।
अस्थूलमित्येतदसन्निरस्य सिद्धं स्वतो व्योमवदप्रतर्क्यम् अतो मृषामात्रमिदं प्रतीतं जहीहि यत्स्वात्मतया गृहीतं ब्रह्माहमित्येव विशुद्धबुद्ध्या विद्धि स्वमात्मानमखण्डबोधम्। एवं प्रकारेण पद्यं वर्तते। आदौ एतस्य पद्यस्य पदच्छेदः। अस्थूलम् इति एतत् अस्मात् निरस्य सिद्धं स्वतः व्योमवत् अप्रतर्क्यम् अतः मृषामात्रम् इदं प्रतीतं जहीहि यत् स्वात्मतया गृहीतं ब्रह्म अहम् इति एव विशुद्धबुद्ध्या विद्धि स्वम् आत्मानम् अखण्डबोधम् इति। पदच्छेदः। यस्य ब्रह्मतत्त्वस्य चर्चा चलति तद् ब्रह्मतत्त्वं कीदृशमस्ति? तर्हि सर्वप्रथमं विशेषणं प्रदत्तम् अस्थूलम्। अर्थात् ब्रह्मतत्त्वं स्थूलं नास्ति, अस्थूलम्। अत्र अनात्मतत्त्वस्य निषेधं कृत्वा व्यतिरेकं कृत्वा सर्वेपि अनुभवं कुर्युः इति अत्र भगवत्पादानाम् एका महती इच्छा अस्ति यत् सर्वेषाम् अनुभवः भवतु। यथा सर्वे जीवन्ति, यथा सर्वे खादन्ति, यथा सर्वे अटन्ति भ्रमन्ति, सर्वाः अपि क्रियाः यथा भवन्ति तद्वद् इयमपि एका क्रिया भवतु यद् अनुभवोऽपि भवति। किन्तु अनुभवः कस्य कर्तव्यः अस्ति? ब्रह्मणः। तर्हि तस्य ब्रह्मणः किं वैशिष्ट्यमस्ति? तर्हि उक्तम् अस्थूलम्। तद् ब्रह्मतत्त्वं स्थूलं नास्ति। ब्रह्मशब्द नपुंसकलिङ्गे वर्तते। भवतु अत्र भगवतः काचित् विशिष्टा विलक्षणा अनुभूतिः कर्तव्या अस्ति, किन्तु तद् ब्रह्मतत्त्वं नपुंसकलिङ्गे वर्तते। इदमेकं तत्त्वमस्ति। अस्माभिः उच्यते मङ्गलाचरणे यथा गुरुः ब्रह्मा अस्ति, गुरुः विष्णुः अस्ति, गुरुः महेशः अस्ति, किन्तु अग्रे उक्तं गुरुः साक्षात् परं ब्रह्म अस्ति। तादृशस्य ब्रह्मणः अत्र चर्चा भवति। तर्हि तत्र सर्वप्रथमं तद् वैशिष्ट्यं किं दर्शितं? यद् ब्रह्मतत्त्वम् अस्थूलं। भगवत्पादानाम् अनुभवः आचार्याः कथयन्ति, तेषाम् अनुभूतिः। अतः अस्माभिरपि तत्र अनुभवः ब्रह्मणः अनुभवः कर्तव्यः अस्ति चेत् तस्य परिचयः आवश्यकः। परिचयेन विना प्रीतिर्न भवति। तर्हि ब्रह्मतत्त्वं कीदृशमस्ति? तर्हि अत्र ब्रह्मभावना विषये भगवत्पादाः कथयन्ति अस्थूलं। सर्वप्रथमं किम् उक्तम्? इदं ब्रह्मतत्त्वम् अस्थूलम् अस्ति। अस्थूलम् इत्यस्य अर्थः भवति स्थूलत्वं नास्ति इति अस्थूलम्। तर्हि अत्र एकं लिखितं विशेषणम् इदम् आत्मतत्त्वस्य अनात्मतत्त्वस्य निषेधः। अनात्मतत्त्वस्य निषेधः। अनात्मतत्त्वं नाम आत्मतत्त्वं नास्ति इति। अर्थात् यत्र यत्र आत्मा अस्ति तत्र तत्र एतस्य अनुभवः भविष्यति, किन्तु विशेषतः मनुष्यदेहे भविष्यति। आत्मानुभवः भवति, एवं च स्वतः सिद्धः भवति। सर्वेपि कर्तुं प्रभवन्ति। यथा उदाहरणाय अग्निः अस्ति। अग्निः यदि अहम् अग्नेः स्पर्शं करोमि, एवं च अग्निः उष्णः अस्ति इति ज्ञानं भवति,
चेत् सः मम अनुभवः यादृशः अस्ति तादृश एव अनुभवः सर्वेषाम् अस्ति। जलस्य स्वभावः अस्ति शैत्यं। शैत्यं नाम गुणस्तवैव सहजः स्वाभाविकी स्वच्छता। किं ब्रूमः शुचिता भवन्ति शुचयः स्पर्शेन यस्यापरे। जलस्य स्वभावः अस्ति यत् जलं शैत्यम् अस्ति, शीतलता अस्ति। तर्हि जलं शीतलम् अस्ति इति यथा मम अनुभवः तद्वत् भवतामपि अनुभवः। शीतस्पर्शवत्यापः इति तर्कसंग्रहे उक्तं वर्तते। तद्वत् यथा जलं शीतलम् अस्ति तद्वत् अग्निः उष्णः अस्ति। तर्हि तस्मिन् विषये यथा अस्माकं स्वकीयः एव अनुभवः अस्ति तद्वत् ब्रह्मतत्त्वविषयेपि स्वकीयः अनुभवः कर्तव्यः। अतः अत्र उक्तं वर्तते यत् स्वतः सिद्धः। द्वितीयं विशेषणं वर्तते ब्रह्मणः। प्रथमं विशेषणं किं? ब्रह्मतत्त्वस्य चर्चा चलति। जीवतत्त्वस्य मुख्यं कार्यमस्ति यत् ब्रह्मतत्त्वस्य परिचयः भवेत्। तर्हि यैः महानुभावैः ब्रह्मतत्त्वस्य सम्पूर्णः परिचयः प्राप्तः अस्ति तादृशस्य महानुभावस्य महापुरुषस्य आश्रयः क्रियते चेत् ज्ञातुं शक्यते यत् एतादृशं ब्रह्मतत्त्वम् अस्ति। पश्चात् अस्माभिः स्वतः एव अनुभवः कर्तव्यः। आदौ परिचयः प्रदीयते भगवत्पादैः। अतः कथयन्ति प्रथमं विशेषणं किम् उक्तम्? अस्थूलम्। द्वितीयं विशेषणं किम् उक्तम्? अनात्मतत्त्वस्य निषेधं कृत्वा व्यक्तिः स्वतः एव एतस्य परिचयं प्राप्तुं शक्नोति। तृतीयं विशेषणम् आकाशवत् असंगम् इदं तत्त्वम्। व्योमवद प्रतर्क्यम् इति अत्र उक्तं वर्तते। व्योमवत्, व्योम नाम आकाशम्, अप्रतर्क्यं नाम तत्र तर्कः न कर्तव्यः। अध्यात्मजगति भावजगति तर्कस्य स्थानं नास्ति, वादस्य स्थानम् अस्ति, विवादस्य स्थानं नास्ति, संवादस्य स्थानम् अस्ति। तर्हि अत्र अवसरे भगवतः श्रीकृष्णस्य कीदृशं वैलक्षण्यमस्ति तस्य एकः विचारः अत्र आगच्छति। कीदृशः सः विचारः? कः सः विचारः? तर्हि भगवद्गीतायां 10मे अध्याये भगवान् श्रीकृष्णः निगदति यत् वादः प्रवदतामहम्, प्रवदताम् अहं वादः। अर्थात विशिष्टं वक्तुं ये जानन्ति तेषु अहं वादः अस्मि इति उक्तम्। प्रवदत्सु अहं वादः। वादः शब्दः स्थापितः। पश्चात् स्वातन्त्र्यं प्रदत्तं मानवाय। यद् वादस्य अग्रे वि उपसर्गः स्थापनीयः अस्ति वा सम उपसर्गः स्थापनीयः वर्तते। इदं त्वयि वर्तते, यथा योग्यं तथा कुरु। यदि वि उपसर्गः स्थाप्यते चेत् विवादः भवति, यदि सम उपसर्गः स्थाप्यते चेत् संवादः भवति। परमात्मना उक्तम् अहं तु शुद्धः वादः अस्मि। इदानीं त्वया अग्रे चिन्ता कर्तव्या, चर्चा कर्तव्या। मम निषेधः कर्तव्यः अस्ति, ईश्वरः नास्ति इति सिद्धं कर्तव्यमस्ति चेत् वि उपसर्गं स्थापयतु, विवादं करोतु। एवं च यदि शास्त्राणाम् अन्वयं कृत्वा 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 यदि ईश्वरः अस्ति, जगदस्ति चेत् जगतः चालकः कश्चिदस्ति, एवं प्रकारेण यदि त्वया सिद्धं कर्तव्यमस्ति चेत् शास्त्राणि पठित्वा पठित्वा अग्रे सम उपसर्गं स्थापयतु। अतः संवादः भवति। अतः उक्तं वादे वादे जायते तत्त्वबोधः, बोधे बोधे भासते चन्द्रचूडः। वादः इति शुद्धशब्दः। पश्चात् उपसर्गानुगुणं तत्र शब्दे अपि चमत्कृतिः आगच्छति। विवादः, संवादः, अनुवादः, एवं प्रकारेण कस्य उपसर्गस्य प्रयोगः क्रियते तेन आधारेण अग्रे यात्रा भवति। अत्र पुनः कथितं यत् ब्रह्मतत्त्वं कीदृशमस्ति? तर्हि उक्तं व्योमवत्। व्योमवत् अर्थात् आकाशवत् व्याप्तमिदं तत्त्वमस्ति,
संकुचिततत्त्वस्य चर्चा नास्ति, तदर्थं स्थानं नास्ति। एतस्य एकः अर्थः भवति, भारतीयपरम्परायां ये केचन सिद्धान्ताः सन्ति ते बहु विस्तृताः सन्ति। सर्वेषामपि जीवानां कल्याणविषये एव तत्र चर्चा चलति। कस्यचित् एकस्यैव अत्र विशेषतः उल्लेखः कृतः अस्ति अथवा तं दृष्ट्वा एव अयं सिद्धान्तः स्थापितः इति न। यः सिद्धान्तः स्थापितः सर्वसिद्धान्तः सर्वेषु लक्षितः भवति वा सर्वेपि तस्य अनुभूतिं कर्तुं प्रभवन्ति। अतः उक्तं यद् ब्रह्मतत्त्वं व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। गुरुतत्त्वमपि तादृशमस्ति, व्योमवद्व्याप्तदेहाय अत्र उक्तमस्ति। तर्हि अत्र पुनः कथितं व्योमवत् अर्थात् व्यापकमिदं तत्त्वं। पुनश्च अग्रे कथितम् अप्रतर्क्यम्। अप्रतर्क्यं नाम किं? तर्करहितं। तत्र तर्कस्य स्थानं नास्ति। मौनं गृहीत्वा स्थातव्यम्। अद्य न भवति, मौनं धृतं, किन्तु ब्रह्मतत्त्वस्य अनुभूतिः न जाता, कश्चित् अनुभवः न जातः चेत् तथा न वक्तव्यं यद् मया तु अनुभवः न कृतः। एकस्मिन् दिवसे न भवति, द्वितीय दिवसे, तृतीय दिवसे, चतुर्थे दिवसे, किन्तु सातत्यं यदि भवति चेत् एकैकस्य विशेषणस्य वैशिष्ट्यं ज्ञातुं शक्यते। अद्य प्रारम्भदशायां ब्रह्मतत्त्वं कीदृशमस्ति तस्य अनुभवः कर्तव्यः चेत् प्रथमस्य एव विशेषणस्य चर्चा कर्तव्या, अर्थात् जनेन तद्विशेषणम् उररीकृत्य उपासना कर्तव्या। एवं च तद्विशेषणमस्ति अस्थूलम्। इदमेव विशेषणं स्मर्तव्यं। किं? ब्रह्मतत्त्वं कीदृशमस्ति? अस्थूलं। स्थूलता नास्ति, स्थूलता नास्ति। पश्चात् शनैः शनैः अग्रे यात्रा क्रियते चेत् अन्यानि विशेषणानि अपि ज्ञेयानि, किन्तु अत्र उक्तं तर्कस्य स्थानं नास्ति, तर्काय स्थानं नास्ति, तर्कस्य स्थानं नास्ति। अप्रतर्क्यम्, तदर्थं शब्दः प्रयुक्तः अस्ति अप्रतर्क्यम्। अतः मृषा मात्रम्। मृषा शब्दस्य अर्थः एकः भवति भ्रान्तिः। यथा यथा अग्रे गम्यते तथा तथा कश्चित् प्रारम्भदशायां तथा वक्ष्यति, विचारयिष्यति यद् इयं भ्रान्तिः अस्ति, किन्तु इदं प्रतीतं यत् प्रतीयते, यदि अग्रे गत्वा भ्रान्तेः प्रतीतिः भवति चेत् जहिः इति अत्र क्रियापदं प्रयुक्तं पुनः एतस्मिन् श्लोके। भ्रान्ति जाता, तर्हि भ्रान्तिं जहिः। भ्रान्तेः अपि, भ्रान्त्याः अपि तत्र स्थानं नास्ति। भवतु मध्ये भ्रान्तिः भविष्यति, भ्रमोऽपि भवति, किन्तु भ्रमं दृष्ट्वा, भ्रान्तिं दृष्ट्वा तत्रैव अन्तिमः निर्णयः न प्रदातव्यः यद् इयं तु एका भ्रान्तिः अस्ति, ब्रह्मतत्त्वं किमपि नास्ति। अतः उक्तम् इदं प्रतीतं यद् प्रतीतं भवति भ्रान्तिविषये जहिः, तस्य निषेधः कर्तव्यः, भ्रमस्य निषेधः कर्तव्यः। स्वात्मतया, निजेच्छया, स्वेनैव तस्य निषेधः भवतु, स्वेनैव तस्य निषेधः भवतु। किन्तु स्वात्मरूपेण गृहीतं नाम अन्तः पतितं यद् ब्रह्मतत्त्वं व्यापकमस्ति तद् ब्रह्मतत्त्वम् अन्तर्जगति पतितमस्ति, तद् बहिः निष्कासनीयं, तस्यैव प्रतीतिः कर्तव्या वर्तते। किं? केन रूपेण? ब्रह्माहमित्येव विशुद्धबुद्ध्या विद्धि स्वमात्मानमखण्डबोधम्। सार्धैकश्लोकः अस्ति अयम्। अतः अत्र उक्तं ब्रह्माहम्। ब्रह्माहम् इत्यस्य पदच्छेदः कर्तव्यः, पुनश्च अन्वयः कर्तव्यः। तर्हि ब्रह्माहम् इत्यस्य पदच्छेदः भवति ब्रह्म अहम्, अन्वयः भवति अहं ब्रह्म। केन प्रकारेण अहं ब्रह्म इत्यस्य बोधः कर्तव्यः?
तदर्थं किं कर्तव्यं? केन प्रकारेण अयं बोधः अयम् अनुभवः कर्तव्यः? तर्हि अग्रे उक्तं विशुद्धबुद्ध्या। विशुद्धबुद्ध्या, विशुद्धबुद्ध्या अर्थात बुद्ध्याः बुद्धेः बुद्ध्याः इति द्वयमपि रूपं भवति। बुद्धि शब्दः अस्ति रुचिवत्, तर्हि रुच्याः रुचेः इति द्वयमपि रूपं भवति। तद्वत् बुद्ध्याः बुद्धेः, किन्तु विशुद्धबुद्धिः। शास्त्रसेवया गुरुसेवया या बुद्धिः शुद्धा भवति सा विशुद्धबुद्धिः। बुद्धिः एवमेव शुद्धा न भवति, कारणं सर्वेषामपि तर्काणाम् आश्रयस्थानं बुद्धिः। किन्तु यावत् कालपर्यन्तं बुद्ध्याः अग्रे वि उपसर्गः न लगति तावत् कालपर्यन्तं कार्यं न भवति। तर्हि बुद्धिः विशुद्धा भवेत्, कर्तव्या अस्ति। भवतु मम मतिः मलिना अस्ति, मम बुद्धिः मलिना अस्ति, किन्तु सा मलिना मतिः कदा शुद्धा भविष्यति? कदा शुद्धा भविष्यति? यदा प्रतिदिनं तस्य यथा यत्किमपि मलिनं भवति तद् मलिनं शुद्धं कर्तव्यमस्ति चेत् किं कर्तव्यं? प्रक्षालनं कर्तव्यं, जलेन प्रक्षालनं कर्तव्यं। तर्हि बुद्धिः मलिना अस्ति, केन प्रक्षालिता भवेत्? तर्हि उक्तं वर्तते अद्विरगात्राणि शुद्ध्यन्ति मनः सत्येन शुद्ध्यति विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुद्ध्यति। बुद्धिः ज्ञानेन शुद्धा भवति, अर्थात ज्ञानं प्राप्तव्यं। ज्ञानप्राप्त्यै किं कर्तव्यं? गुरुशुश्रूषया विद्या, गुरोः शुश्रूषा कर्तव्या, गुरुसेवा कर्तव्या। अत्र गुरुशब्दस्य एकः अर्थः भवति ग्रन्थः इति कृत्वा ये पञ्जाबप्रदेशे निवसन्ति तेषां सर्वेषामपि अध्यात्मग्रन्थः कः? गुरुग्रन्थः। अस्माकं गुरुः अस्ति अयं ग्रन्थः इति गुरुग्रन्थः। ग्रन्थगुरुः इति न उक्तं, गुरुग्रन्थः। आदौ गुरुः एव भवतु, किन्तु यदि गुरुविषये पूर्णं मार्गदर्शनं न लभ्यते, कश्चित् समर्थमहापुरुषः अस्माकं हस्तं न स्वीकरोति चेदयं ग्रन्थः अस्ति पुनः गुरुवत् मार्गदर्शनं करिष्यति। गुरुग्रन्थ साहेब इति अस्माभिः उच्यते। तदर्थं समर्पणम् आवश्यकम्। गुरुः किमपि वदति, गुरुः किमपि कथयति चेद अस्माभिः पूर्णश्रद्धया तत् स्वीकर्तव्यम् इति तेषां परंपरा वर्तते इति कृत्वा ते वदन्ति शिक्षाः। किं वदन्ति? जो बोले सो निहाल, सत् श्री अकाल। यद् किमपि उच्यते तत् स्वीक्रियते। तर्हि गुरुः भवति वा ग्रन्थः भवति, बुद्धिर्ज्ञानेन शुद्ध्यति। अत्र अस्माकं चर्चायाः विषयः वर्तते बुद्धिः केन शुद्धा भवति। तर्हि बुद्धिर्ज्ञानेन शुद्ध्यति इति उक्तं, शास्त्रेषु उक्तं। ज्ञानं कुतः आगच्छति? तर्हि गुरोः। यदि गुरुः न लभ्यते चेत् ग्रन्थः, गुरुग्रन्थः। तर्हि अत्र ग्रन्थनिष्ठा कीदृशी भवति वा ग्रन्थनिष्ठा अर्थात् किं? तदर्थम् एकवारं शिक्षाणां जीवनं द्रष्टव्यं। पंजाब प्रदेशे ये निवसन्ति एवं च अत्र श्रद्धा वर्तते सिख धर्मे, तत्र ते गुरुग्रन्थ साहेब इति वदन्ति। तर्हि तेषां ग्रन्थनिष्ठा कीदृशी अस्ति? कारणं ते ग्रन्थाय एव गुरुशब्दस्य प्रयोगं कृत्वा व्यवहरन्ति। गुरुग्रन्थः अयं न केवलं ग्रन्थः, गुरुग्रन्थः। अस्माकं परंपरायाम् अध्यात्म परंपरायां प्रायः सर्वेपि ग्रन्थाः गुरुसदृशाः सन्ति। एकोपि ग्रन्थः तादृशः नास्ति। अष्टावक्र गीता भवतु वा भगवद्गीता वा रामायणं वा महाभारतं वा विवेकचूडामणि वा यत्किमपि ये केचन ग्रन्थाः सन्ति गुरुग्रन्थाः। किन्तु अत्र उक्तं यद् विशुद्धया बुद्ध्या, विशुद्ध बुद्ध्या विद्धि। विद्धि अर्थात विद्धि इति क्रियापदं वर्तते। विज्ञाने धातोः लोट्लकारे मध्यमपुरुष एकवचनस्य क्रियापदमस्ति। विद्धि अर्थात जानीहि।
त्वया स्वतः एव इदं ज्ञेयमस्ति, अनुभवः भविष्यति, अनुभूतिः भविष्यति, किन्तु कदा? बुद्धि विशुद्धा भविष्यति तदा। किन्तु कस्य? तव। यदि तव बुद्धि शुद्धा भविष्यति चेत् तव एव अनुभूतिः भविष्यति। एकस्य बुद्धिः शुद्धा भवति एवं द्वितीयः अनुभवं करोति, एतादृशं न भवति। मलिना बुद्धिः या वर्तते तां बुद्धिं सम्यक् प्रकारेण प्रक्षाल्य विशुद्धां बुद्धिं कृत्वा स्वतः एव विद्धि जानीहि किं स्वम् आत्मानं, स्वस्य आत्मनः परिचयः त्वया प्राप्तव्यः। अर्थात् एतस्मिन् विषये मुख्यं तात्पर्यं किम् अस्ति एतस्य श्लोकस्य? तर्हि बुद्धि मध्ये अस्ति। एतस्मिन् भागे ब्रह्मतत्त्वम् अस्ति, एतस्मिन् भागे आत्मतत्त्वम् अस्ति। किन्तु यदि बुद्धि मलिना अस्ति चेत् न ब्रह्मतत्त्वस्य अनुभवः भविष्यति न आत्मतत्त्वस्य अनुभवः भविष्यति। अतः प्रथमं कार्यं किम् अस्ति? अस्माकं प्रथमं दायित्वं किम् अस्ति चेदत्र उक्तमस्ति यत् बुद्धिः शुद्धा भवतु। पश्चात् ब्रह्मतत्त्वं स्थूलमस्ति, स्वतः सिद्धं कर्तव्यमस्ति, आकाशवद् व्यापकमस्ति, तत्र तर्कः कर्तव्यः नास्ति। एवं सर्वेण एवं प्रकारेण सर्वम् अग्रे शनैः शनैः चलिष्यति। किन्तु मध्ये बुद्धिः अस्ति। अत्र ब्रह्मतत्त्वम्, अत्र आत्मतत्त्वं नाम अहं। मध्ये बुद्धिः, एतयोर्द्वयोर्मध्ये बुद्धिः अस्ति। यदा बुद्धिः शुद्धा भवति, अहम् अत्र आगच्छति चेत् अहं ब्रह्म इति सम्मिलितं पदं भवति, संयुक्तपदं भवति, समस्तपदं भवति। पश्चात् अस्माभिः उच्यते ब्रह्माहं वा अहं ब्रह्मास्मि इति भवति। किन्तु अत्र उक्तं बुद्धिः एव अत्र कारणरूपा अस्ति। कारणरूपा नाम मलिना अस्ति, तेन कारणेन बुद्धिः मलिना अस्ति, शुद्धा नास्ति, तेन कारणेन अयम् अनुभवः न भवति, इयम् अनुभूतिः न भवति। कः अनुभवः? ब्रह्माहं। का अनुभूतिः? ब्रह्मास्मि। तर्हि अत्र उक्तं स्वम् आत्मानम्, अर्थात् स्वस्य एव आत्मा, तम आत्मानम् अखण्डबोधम्, आत्मनि ज्ञानस्य अखण्डबोधः अस्ति। व्याख्यानस्य किमर्थम् आवश्यकता वर्तते? सर्वेपि ज्ञानिनः सन्ति। अस्माकं भारतीयपरम्परायां ये दार्शनिकग्रन्थाः सन्ति ते सर्वेपि दार्शनिकग्रन्थाः कथयन्ति यत् सर्वेपि ज्ञानिनः सन्ति। तर्हि किमर्थं ज्ञानस्य आवश्यकता? किमर्थम् एतस्य सत्रस्य आवश्यकता? तर्हि तस्य तात्पर्यमस्ति तद् ज्ञानं शुद्धं कर्तव्यमस्ति इति न, किन्तु तस्मिन् ज्ञाने आवरणम् आगतमस्ति। तद् आवरणं दूरं भवति चेत् ज्ञानस्य प्रकाशः भवति। यथा सूर्यस्तु अस्ति एव, अखण्डतया अस्ति सूर्यः, किन्तु मध्ये आगच्छति व्योम, एकम् आकाशतत्त्वं मध्ये आगच्छति। आकाशे सूर्यः अस्ति, किन्तु पुनः मेघः आगच्छति मध्ये, किन्तु पुनः वायुना यदा सः मेघः दूरं भवति, अपसरति, पश्चात् सूर्यस्तु तत्र अस्ति एव। तद्वद् अस्माकम् आत्मनि सर्वमपि ज्ञानं निहितमस्ति। यथा रुद्राष्टाध्याय्याम् उक्तं वर्तते यस्मिन् रचः सामजजो घोकिजस्मिन् रथना भाविवाराः सुखारथिरश्वा, एवं प्रकारेण तन्मे मनः शिव संकल्पमस्तु इत्यत्र यथा प्रोक्तं वर्तते। तर्हि अत्र पुनः एतत् स्मर्तव्यं, सावधानतया शृणु। ज्ञाने आवरणमस्ति, कस्य? मायायाः मलिनमत्याः। तस्य निवारणं न भवति तावत् शुद्धज्ञानस्य शुद्धात्मतत्त्वस्य बोधः न भविष्यति। इदमेव कथनस्य तात्पर्यं वर्तते। तर्हि अनुभवः कर्तव्यः अस्ति। यदि उपनिषत्सु आत्मतत्त्वविषये उक्तमस्ति यद् आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः। उपनिषदः इदं वचनं वर्तते, आत्मा वा अरे द्रष्टव्यः, अर्थात् आत्मदर्शनं कर्तव्यं। किन्तु दर्शने बाधा भवति, स्पष्टं न दृश्यते। स्पष्टं न दृश्यते चेत् दृश्ये मलिनता अस्ति इति न, कदाचित् मम दृष्टौ अपि मलिनता स्यात्।
अतः मया द्रष्टव्यम्, अहं सम्यक् प्रकारेण द्रष्टुं न शक्नोमि चेत् सर्वादौ मया किं कर्तव्यं? मम नेत्रयोः परीक्षणं कर्तव्यं। यत् किमर्थमहं सम्यक् प्रकारेण न पश्यामि, तस्य कारणं किं? सदा सर्वदा वस्तुषु एव दोषः भवति इति न, कदाचित् अस्माकं दृष्टौ अपि दोषः भवति। तन्निवारणाय किं कर्तव्यम्? आत्मपरीक्षणम्, आत्मनिरीक्षणम्, आत्मावारे द्रष्टव्यः। दृष्टः, बहुदृष्टः, प्रकाशः दृष्टः, पश्चादुक्तम् आत्मावारे द्रष्टव्यः, श्रोतव्यः। पुनः आत्मतत्त्वस्य यस्मिन् यस्मिन् ग्रन्थे चर्चा कृता अस्ति तत्र तत्र आत्मतत्त्वविषये श्रोतव्यम्। नेत्राभ्यां विलोकितं कश्चित् अनुभवः जातः, नेत्रे कथयतः यद् उत्तमं मया यद् दृश्यं मया दृष्टं, पश्चात् कर्णौ अपि वक्ष्यतः यद् मया आत्मतत्त्वविषये श्रुतम्। आत्मावारे द्रष्टव्यः, श्रोतव्यः, पश्चात् मन्तव्यः। मन्तव्यः नाम मननं कर्तव्यं। नेत्राभ्यां यद् दृष्टं, कर्णाभ्यां यत् श्रुतं, तत्र चिन्तनं, मननं द्वाभ्यामेव भवति विशेषतः। कारणं ब्रह्मतत्त्वस्य स्पर्शस्तु भवति, नान्यथा तृतीयं ज्ञानेन्द्रियं वर्तते स्पर्श, स्पर्शेन्द्रियं, स्पर्शेणापि भवति। तर्हि वायोः स्पर्शः भवति, वायुतत्त्वस्य दर्शनं न भवति, वायुतत्त्वस्य श्रवणं भवति। कारणं ध्वनिः आगच्छति वायोः, किन्तु वायोः स्पर्शोऽपि भवति, अनुभवः वर्तिते। शीतस्पर्शवान् आत्मा, शीतस्पर्शवान् वायुः, वायोः अपि इदं लक्षणं प्रदत्तं वर्तते। यत् स्पर्शवान् अस्ति तस्य स्पर्शः भवति। तर्हि यदा यत् किमपि मया दर्शनीयमासीत् तद् दृष्टं, यदा यत् किमपि मया श्रोतव्यमासीत् आत्मतत्त्वविषये तत् श्रुतं, पश्चात् मया स्वतः मननं कर्तव्यम्। एकान्ते सुखमास्यताम्, एकान्ते उषित्वा स्थित्वा मननं कर्तव्यं। पश्चात् निदिध्यासितव्यं। निदिध्यासितव्यं नाम अनुभूतिः, अनुभवः, आचरणे ज्ञानम्। एवं प्रकारेण अत्र प्रोक्तं वर्तते। तर्हि अत्र पुनः उपनिषत्सु यत्किमपि उक्तं वर्तते तत् साररूपं तत्त्वम् अत्र लक्षितं भवति। यत् अद्य अस्माभिः एकः एव अनुभवः कर्तव्यः वा एकस्य एव वाक्यस्य चर्वणा कर्तव्या, चिन्तनं कर्तव्यम् आदिनं। चर्चायाः चिन्तनस्य कः विषयः? तर्हि एकः एव विषयः, ब्रह्मतत्त्वं स्थूलं नास्ति, अयमेव अस्थूलम्, अस्थूलम् इति उक्तं, प्रारम्भे एव उक्तं। तर्हि एवं प्रकारेण पश्चात् द्वितीयः अनुभवः। बाल्यावस्थायां यदा अस्माभिः प्रथमवारमेव शालां प्रति यात्रा कृता, तस्मिन् समये शिक्षकः शनैः शनैः पाठयति यत् अयं प्रथमः, एकः इति अस्माभिः पठितम्। एकः इति यावत् कालपर्यन्तं सिद्धं न भवति तावत् कालपर्यन्तं द्वितीयः, द्वयं नागच्छति, तस्यैव पुनः पुनः आवर्तनं कर्तव्यं भवति। एकः एकः एवं प्रकारेण तस्य घर्षणं कर्तव्यं भवति। घृष्टं घृष्टं पुनरपि पुनः चन्दनं चारुगन्धं। तर्हि पुनः पुनः तस्य घर्षणं कर्तव्यम्, आवर्तनं कर्तव्यं, दृढं कर्तव्यं। तर्हि अद्य इदमेव एकमेव तत्त्वम् अद्य किं? ब्रह्मतत्त्वं स्थूलं नास्ति, अस्थूलं तत्त्वं ब्रह्मतत्त्वं। ब्रह्मतत्त्वस्य प्रथमं वैशिष्ट्यं किमस्ति? यदि कश्चित् पृच्छति, न कोऽपि पृच्छति चेदपि अस्माभिः स्वतः एव एतस्मिन् विषये विचारः कर्तव्यः। किन्तु सः विचारः कः? ब्रह्मतत्त्वं स्थूलं नास्ति, अथवा ब्रह्मतत्त्वम् अस्थूलम् अस्ति। प्रायः अस्ति इति भावेनैव वाक्यानि द्रष्टव्यानि, नास्ति इति भावनया न द्रष्टव्यानि। ब्रह्मतत्त्वम् अस्थूलम् अस्ति इत्यस्यैव विपरीततया वक्तुं शक्यते चेत् ब्रह्मतत्त्वं स्थूलं नास्ति, किन्तु अस्ति इति संज्ञया अन्वयः कर्तव्यः, नास्ति इति भावनया व्यतिरेकः न कर्तव्यः। वाक्यं
वाक्यस्य तात्पर्यम् एकमेव भवति, किन्तु सकारात्मकदृष्ट्या एव तद्द्रष्टव्यं यत् ब्रह्मतत्त्वम् अस्थूलम् अस्ति। एतस्यैव विचारः कर्तव्यः। अस्थूलम् अस्ति, अस्थूलम् अस्ति, अस्थूलम् अस्ति, ब्रह्मतत्त्वम् अस्थूलम् अस्ति, एवं भावना कर्तव्या। अत्र ब्रह्मभावना अस्ति, विषयः चलति ब्रह्मभावना। अस्तु, तर्हि कालः सञ्जातः। द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ